अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनयुक्तं बाहुभिर्दशभिर्युक्ति सर्वकामार्थ सिद्धिदम्। ओम नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दरी। यत्देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयननरयुक्तं बाहुभिर्दर्शभियुक्ति सर्वकामार्थसिद्धिदम्। ॐ नमो भगवते पंचमुखाय हनुमते रुद्रावताराय सर्वदुष्टग्रह बाधा विनाशाय सर्वरोग निवाराय सर्वशत्रु संहाराय रामदूताय स्वाहा।